नारायणीयं प्रथमदशकं भगवत्स्वरूपम् सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दुष्टमात्रे पुनरुरुपुरुषार्धात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम् एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलब्धेयधन्यत् तन्वा वाचा धिया वा भजति बत जनः शुद्रतैव स्फुटेयम् एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः सत्वं यत्तत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाध्यदच्छादित परसुखचिद्गर्भनिर्भासरूपं तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्ता वलिसुभगतमे निर्मला ब्रह्मसिन्धु कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कला स्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवाकुण्ठवैकुण्ठरूपं तत्ते प्रत्यग्रधारा थरललितकला यावलीकेलिकारं लावण्यस्सैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारं लक्ष्मीनिःशङ्खलीला निलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथा कष्टाते सृष्टिचेष्टा बहुतरभवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैवमाद्याभिजाने नो चेज्जीवा कथं वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधां बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैर्यनभ्यर्दितानपि अर्धान् कामानजस्रं वितरसि परमानन्दसान्द्रां गतिं च इत्थं निःशेषलभ्यो निरवधिकफला पारिजातो हरे त्वं शुद्रं तं शक्रवाटी द्रुममभिलषति व्यर्थवर्धिव्रजोऽयम् कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्पीतभाग्याः त्वं चात्मा रामये वेत् अतुलगुणगणा
धारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजस्संहारिवीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अंगासंगा सदा श्रीरखिलविदसिना क्वापि ते संगवार्ता तद्वातागारवासिन् मुरहर भगवत् शब्दमुख्याश्रयोऽसि नारायण अखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।